चिञ्चाव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारामूर्तये ब्रह्मणे नमः। यथङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहम्। सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरुः पादोदकं पीत्वा शेषं शिरसि धारयन्। अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरुः पादोदकं पिबेत्। काशीक्षेत्रं निवासश्च जाह्नवी चरणोदकं गुरुः विश्वेश्वरसाक्षात् तारकं ब्रह्मनिश्चयः। गुकारः प्रथमो वर्णः मायादिगुणभासकः ऋकारोऽस्ति परं ब्रह्मा मायाभ्रान्तिविमोचकं। कर्मणा मनसा वाचा सर्वदाराधयेद्गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ। शरीरमिन्द्रियं प्राणम् अर्थस्वजनबान्धवान् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत्। गुरुरेको जगत्सर्वं ब्रह्मविष्णुशिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेद्गुरुं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्री साईनाथ महाराज की जय, भरद्वाज महाराज की जय, गुरुदेव दत्त की जय। 2025 సంవత్సరం జనవరి 70వ తేదీ గురువారం సద్గురుమూర్తుల పాదపద్మములకు మన్నవ సత్యం పుష్పాంజలి సమర్పిస్తూ ఉన్నాడు. శ్రీ గురు చరణం శరణం శరణం.